ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्याः द्वितीयभागस्य सप्तविंशः पाठः। सप्तविंशः अकारान्तः पुल्लिङ्गः, सप्तविंशः शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः, पाठशब्दः प्रथमा विभक्तिः एकवचनं। सप्तविंशः विशेषणं, पाठः विशेष्यः। सप्त च विंशतिश्च सप्तविंशतिः, सप्तविंशतेः पूर्णः सप्तविंशः। 27वां पाठ। पाण्डवानां द्यूतक्रीडा। पाण्डवानां अकारान्तः पुल्लिङ्गः, पाण्डवशब्दः षष्ठी विभक्तिः बहुवचनं। द्यूतक्रीडा आकारान्तः स्त्रीलिङ्गः, द्यूतक्रीडा शब्दः प्रथमा विभक्तिः एकवचनं। पाण्डोरपत्यं पाण्डवः तेषां पाण्डवानां, द्यूतस्य क्रीडा द्यूतक्रीडा, पाण्डवों की द्यूतक्रीडा। अथ द्रुपदसम्बन्धिनः पाण्डवाः हस्तिनापुरं यदा निवर्तन्त तदा धृतराष्ट्रस्तेभ्यो राज्यार्धमयच्छत्। अथ अव्ययः द्रुपदसम्बन्धिनः, नकारान्तः पुल्लिङ्गः, द्रुपदसम्बन्धिन् शब्दः प्रथमा विभक्तिः बहुवचनं। पाण्डवाः अकारान्तः पुल्लिङ्गः, पाण्डवशब्दः प्रथमा विभक्तिः बहुवचनं। हस्तिनापुरम् अकारान्तः नपुंसकलिङ्गः, हस्तिनापुरशब्दः द्वितीया विभक्तिः एकवचनं। यदा अव्ययः न्यवर्तन्त, निपूर्वक वृतुवर्तने धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। तदा अव्ययः धृतराष्ट्रः अकारान्तः पुल्लिङ्गः, धृतराष्ट्रशब्दः प्रथमा विभक्तिः एकवचनं। तेभ्यः सर्वनामपुल्लिङ्ग तत्शब्दः चतुर्थी विभक्तिः बहुवचनं। राज्यार्धं अकारान्तः नपुंसकलिङ्ग, राज्यार्धशब्दः द्वितीया विभक्तिः एकवचनं। अयच्छत् दाणदाने धातुः लङ्लकार प्रथमपुरुषः एकवचनं। द्रुपदसम्बन्धिनः विशेषणं, पाण्डवाः विशेष्यः। द्रुपदस्य सम्बन्धी द्रुपदसम्बन्धी ते द्रुपदसम्बन्धिनः। पाण्डोरपत्यं पाण्डवः ते पाण्डवाः। धृतं राष्ट्रं येन सः धृतराष्ट्रः। राज्यस्य अर्धं राज्यार्धं तत् राज्यार्धम्। द्रुपद संबंधी पांडव जब हस्तिनापुर को लौटे तब धृतराष्ट्र उनको आधा राज्य दिया। तत्र संस्थापितं तैरिंद्रप्रस्थं नाम नगरम। तत्र अव्ययः संस्थापितम् अकारान्तः नपुंसकलिङ्ग, संस्थापित शब्दः प्रथमा विभक्तिः एकवचनं। तैः सर्वनाम पुल्लिङ्ग तत्शब्दः तृतीया विभक्तिः बहुवचनं। इंद्रप्रस्थम् अकारान्तः नपुंसकलिङ्ग, इंद्रप्रस्थशब्दः प्रथमा विभक्तिः एकवचनं। नाम नकारान्तः नपुंसकलिङ्ग, नामन् शब्दः प्रथमा विभक्तिः एकवचनं। नगरम् अकारान्तः नपुंसकलिङ्ग, नगरशब्दः प्रथमा विभक्तिः एकवचनं। वहाँ उनके द्वारा इंद्रप्रस्थ नाम का नगर स्थापित किया गया। राजनीत्यां कुशलो युधिष्ठिरः सततं प्रायतत प्रजानां कल्याणाय। राजनीत्यां इकारान्तः स्त्रीलिङ्गः, राजनीति शब्दः सप्तमी विभक्तिः एकवचनं। कुशलः अकारान्तः पुल्लिङ्गः, कुशलशब्दः प्रथमा विभक्तिः एकवचनं। युधिष्ठिरः अकारान्तः पुल्लिङ्गः, युधिष्ठिरशब्दः प्रथमा विभक्तिः एकवचनं। सततम् अव्ययः प्रायतत यति प्रयत्ने धातुः, प्रपूर्वक यति प्रयत्ने धातुः लङ्लकार प्रथमपुरुषः एकवचनं। प्रजानाम् आकारान्तः स्त्रीलिङ्गः, प्रजाशब्दः षष्ठी विभक्तिः बहुवचनं। कल्याणाय अकारान्तः नपुंसकलिङ्ग, कल्याणशब्दः चतुर्थी विभक्तिः एकवचनं। कुशलः विशेषणं, युधिष्ठिरः विशेष्यः। राज्यनीतिः राजनीतिः तस्यां राजनीत्यां। युधिष्ठिरः युधिष्ठिरः। राजनीति में कुशल युधिष्ठिर निरंतर प्रजा के कल्याण के लिए प्रयत्न किया।
अचिरात् समृद्धमभवत् तेषां राज्यं विक्रमश्च प्रसिद्धिमभजत्। अचिरात् अव्ययः समृद्धम् अकारान्तः नपुंसकलिङ्ग समृद्धशब्दः प्रथमा विभक्तिः एकवचनम् अभवत् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं तेषां सर्वनामपुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः बहुवचनं राज्यम् अकारान्तः नपुंसकलिङ्ग राज्यशब्दः प्रथमा विभक्तिः एकवचनं विक्रमः अकारान्तः पुल्लिङ्गः विक्रमशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः प्रसिद्धिम् इकारान्तः स्त्रीलिङ्गः प्रसिद्धिशब्दः द्वितीया विभक्तिः एकवचनम् अभजत् भजसेवायां धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। शीघ्र ही उनका राज्य समृद्ध हुआ और पराक्रम प्रसिद्धि को प्राप्त हुआ। तच्छ्रुत्वा मत्सरेण संतप्ताः कौरवास्तेषां नाशोपायं चिन्तितवन्तः। तत् सर्वनाम नपुंसकलिङ्ग तत्शब्दः द्वितीया विभक्तिः एकवचनं श्रुत्वा अव्ययः मत्सरेण अकारान्तः पुल्लिङ्गः मत्सरशब्दः तृतीया विभक्तिः एकवचनं संतप्ताः अकारान्तः पुल्लिङ्गः संतप्तशब्दः प्रथमा विभक्तिः बहुवचनं कौरवाः अकारान्तः पुल्लिङ्गः कौरवशब्दः प्रथमा विभक्तिः बहुवचनं तेषां सर्वनामपुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः बहुवचनं नाशोपायम् अकारान्तः पुल्लिङ्गः नाशोपायशब्दः द्वितीया विभक्तिः एकवचनं चिन्तितवन्तः तकारान्तः पुल्लिङ्गः चिन्तितवत् शब्दः प्रथमा विभक्तिः बहुवचनं। संतप्ताः विशेषणं कौरवाः विशेष्यः। नाशस्य उपायः नाशोपायः तं नाशोपायम्। वह सुनकर ईर्ष्या से संतप्त कौरव उनके नाश के उपाय को सोचे। द्यूतकर्मणि प्रसक्तं धर्मराजं समाह्वयन्त ते शकुनि प्रेरिताः। द्यूतकर्मणि नकारान्तः नपुंसकलिङ्ग द्यूतकर्म शब्दः सप्तमी विभक्तिः एकवचनं प्रसक्तम् अकारान्तः पुल्लिङ्गः प्रसक्तशब्दः द्वितीया विभक्तिः एकवचनं धर्मराजम् अकारान्तः पुल्लिङ्गः धर्मराजशब्दः द्वितीया विभक्तिः एकवचनं समाह्वयन्त संपूर्वक ह्वये स्पर्धायां शब्दे च धातुः लङ्लकार प्रथमपुरुषः बहुवचनं ते सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः बहुवचनं शकुनि प्रेरिताः अकारान्तः पुल्लिङ्गः शकुनि प्रेरितशब्दः प्रथमा विभक्तिः बहुवचनं प्रसक्तं विशेषणं धर्मराजं विशेष्यः ते विशेषणं शकुनि प्रेरिताः विशेष्यः। द्यूतस्य कर्म द्यूतकर्म तस्मिन् द्यूतकर्मणि प्रकर्षेण सक्तः प्रसक्तः तं प्रसक्तं। धर्मस्य राजा धर्मराजः तं धर्मराजम्। शकुनिना प्रेरितः शकुनि प्रेरितः ते शकुनि प्रेरिताः। शकुनि से प्रेरित वे द्यूतकर्म में प्रसक्त धर्मराज को बुलाए। तत्र च धनं धान्यं राज्यं भार्यां पांडवांश्च अजयन्। तत्र अव्ययः च अव्ययः धनम् अकारान्तः नपुंसकलिङ्ग धनशब्दः द्वितीया विभक्तिः एकवचनं धान्यम् अकारान्तः नपुंसकलिङ्ग धान्यशब्दः द्वितीया विभक्तिः एकवचनं राज्यम् अकारान्तः नपुंसकलिङ्ग राज्यशब्दः द्वितीया विभक्तिः एकवचनं भार्याम् आकारान्तः स्त्रीलिङ्गः भार्याशब्दः द्वितीया विभक्तिः एकवचनं पाण्डवान् अकारान्तः पुल्लिङ्गः पाण्डवशब्दः द्वितीया विभक्तिः बहुवचनं च अव्ययः अजयन् जी जये धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। और वहाँ धन धान्य राज्य पत्नी और पांडवों को जीते। तदा द्रौपदीम् आकर्षन् मदाविलिप्ताः कौरवाः राजसभायां तदा अव्ययः द्रौपदीम् ईकारान्तः स्त्रीलिङ्गः द्रौपदी शब्दः द्वितीया विभक्तिः एकवचनम् आकर्षन् आङ् पूर्वक कृशविलेखने धातुः लङ्लकार प्रथमपुरुषः बहुवचनं मदाविलिप्ताः अकारान्तः पुल्लिङ्गः मदाविलिप्तशब्दः प्रथमा विभक्तिः बहुवचनं कौरवाः अकारान्तः पुल्लिङ्गः कौरवशब्दः प्रथमा विभक्तिः बहुवचनं राजसभायाम् आकारान्तः स्त्रीलिङ्गः राजसभाशब्दः सप्तमी विभक्तिः एकवचनं। मदाविलिप्ताः विशेषणं कौरवाः विशेष्यः।
मदेन विलिप्तः मदाविलिप्तः ते मदाविलिप्ताः। राज्यः सभा राजसभा तस्यां राजसभायां। तब घमंड से लिप्त कौरव राजसभा में द्रौपदी को खींचकर लाए। तस्मिन् प्रसंगे तस्याः रक्षणं कृतं भगवता वासुदेवेन। तस्मिन् सर्वनाम पुल्लिंग तत्शब्दः सप्तमी विभक्तिः एकवचनं प्रसंगे अकारान्तः पुल्लिंगः प्रसंगशब्दः सप्तमी विभक्तिः एकवचनं तस्याः। सर्वनाम स्त्रीलिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं रक्षणम् अकारान्तः नपुंसकलिंग रक्षणशब्दः प्रथमा विभक्तिः एकवचनं कृतम् अकारान्तः नपुंसकलिंग कृतशब्दः प्रथमा विभक्तिः एकवचनं भगवता तकारान्तः पुल्लिंगः भगवत् शब्दः तृतीया विभक्तिः एकवचनं वासुदेवेन अकारान्तः पुल्लिंगः वासुदेव शब्दः तृतीया विभक्तिः एकवचनं। तस्मिन् विशेषणं प्रसंगे विशेष्यः। भगवता विशेषणं वासुदेवेन विशेष्यः। भगः स्यास्तीति भगवान् तेन भगवता। वसुदेवस्यापत्यं वासुदेवः तेन वासुदेवेन। उस प्रसंग में भगवान वासुदेव के द्वारा उसकी रक्षा की गई। ततः पांडवाः द्रौपद्या सह वनमसेवन्त। ततः अव्ययः पांडवाः अकारान्तः पुल्लिंगः पांडवशब्दः प्रथमा विभक्तिः बहुवचनं द्रौपद्या ईकारान्तः स्त्रीलिंगः द्रौपदी शब्दः तृतीया विभक्तिः एकवचनं सः अव्ययः वनम् अकारान्तः नपुंसकलिंग वनशब्दः द्वितीया विभक्तिः एकवचनं असेवन्त शेवरे सेवने धातुः लंग्लकार प्रथम पुरुषः बहुवचनम। उसके बाद पांडव द्रौपदी के साथ वन का सेवन किए। निर्जने वने तैर्नीतानि त्रयोदश वर्षाणि। निर्जने अकारान्तः नपुंसकलिंग निर्जन शब्दः सप्तमी विभक्तिः एकवचनं वने अकारान्तः नपुंसकलिंग वनशब्दः सप्तमी विभक्तिः एकवचनं तैः सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः बहुवचनं नीतानि अकारान्तः नपुंसकलिंग नीतशब्दः प्रथमा विभक्तिः बहुवचनं त्रयोदश नकारान्तः नपुंसकलिंग त्रयोदश शब्दः प्रथमा विभक्तिः बहुवचनं वर्षाणि अकारान्तः नपुंसकलिंग वर्षशब्दः प्रथमा विभक्तिः बहुवचनं। निर्जने विशेषणं वने विशेष्यः। नीतानि त्रयोदश विशेषणे वर्षाणि विशेष्यः। निर्गतो जनो यस्मात् तत् निर्जनम तस्मिन् निर्जने। उनके द्वारा निर्जन वन में 13 वर्ष व्यतीत किए गए। तत्र समये समये योगेश्वरः श्रीकृष्णस्तान् अरक्षत्। तत्र अव्ययः समये अकारान्तः पुल्लिंगः समयशब्दः सप्तमी विभक्तिः एकवचनं योगेश्वरः अकारान्तः पुल्लिंगः योगेश्वरशब्दः प्रथमा विभक्तिः एकवचनं श्रीकृष्णः अकारान्तः पुल्लिंगः श्रीकृष्णशब्दः प्रथमा विभक्तिः एकवचनं तान् सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं अरक्षत् रक्षपालने धातुः लङ्लकार प्रथमपुरुषः एकवचनं। योगेश्वरः विशेषणं श्रीकृष्णः विशेष्यः। योगानाम् ईश्वरः योगेश्वरः। वहाँ समय समय पर योगेश्वर श्री कृष्ण उनकी रक्षा की। तेपि सच्छीलाः सदा भक्तिपरायणास्तं बह्वमन्यन्त। ते सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः बहुवचनम् अपि अव्ययः सच्छीलाः अकारान्तः पुल्लिंगः सच्छीलशब्दः प्रथमा विभक्तिः बहुवचनं सदा अव्ययः भक्तिपरायणाः अकारान्तः पुल्लिंगः भक्तिपरायणशब्दः प्रथमा विभक्तिः बहुवचनं तं सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं बहु अव्ययः अमन्यन्त। मनज्ञाने धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। सत्शीलं यस्य सः सत्शीलः ते सच्छीलाः। भक्तौ परायणः भक्तिपरायणः ते भक्तिपरायणाः। अच्छे स्वभाव वाले सदा भक्ति में अनुरक्त वे भी उसको बहुत माने। अनेन क्रमेण अज्ञातवासात् प्रत्यावृत्ताः पाण्डुपुत्राः स्वराज्यं
धृतराष्ट्रम् अयाचन्त। अनेन सर्वनामपुल्लिंग इदं शब्दः तृतीया विभक्तिः एकवचनं क्रमेण अकारान्तः पुल्लिङ्गः क्रमशब्दः तृतीया विभक्तिः एकवचनम् अज्ञातवासात् अकारान्तः पुल्लिङ्गः अज्ञातवासशब्दः पंचमे विभक्तिः एकवचनं प्रत्यावृत्ताः अकारान्तः पुल्लिङ्गः प्रत्यावृत्तशब्दः प्रथमा विभक्तिः बहुवचनं पाण्डुपुत्राः अकारान्तः पुल्लिङ्गः पाण्डुपुत्रशब्दः प्रथमा विभक्तिः बहुवचनं स्वराज्यम् अकारान्तः नपुंसकलिङ्गः स्वराज्यशब्दः द्वितीया विभक्तिः एकवचनं धृतराष्ट्रम् अकारान्तः नपुंसकलिङ्गः अकारान्तः पुल्लिङ्गः धृतराष्ट्रशब्दः द्वितीया विभक्तिः एकवचनम् अयाचन्त। टुयाच्री याच्यायां धातुः लङ्लकार प्रथमपुरुषः बहुवचनम्। अनेन विशेषणं क्रमेण विशेष्यः। प्रत्यावृत्ताः विशेषणं पाण्डुपुत्राः विशेष्यः। अज्ञातः वासः अज्ञातवासः तस्मात् अज्ञातवासात्। पाण्डोः पुत्रः पाण्डुपुत्रः ते पाण्डुपुत्राः। स्वस्य राज्यं स्वराज्यं तत् स्वराज्यम्। इस क्रम से अज्ञातवास से लौटे हुए पांडुपुत्र धृतराष्ट्र से अपने राज्य को मांगे, परम सोच्याग्र मात्रामपि भूमिं दातुं नैच्छन् दुर्योधनादयः कौरवाः। परम अव्ययः सोच्याग्र मात्राम् आकारान्तः स्त्रीलिङ्गः सोच्याग्र मात्रा शब्दः द्वितीया विभक्तिः एकवचनम् अपि अव्ययः भूमिम् इकारान्तः स्त्रीलिङ्गः भूमिशब्दः द्वितीया विभक्तिः एकवचनं दातुम् अव्ययः नैच्छन् न अव्ययः ऐच्छन्। इषु इच्छायां धातुः लङ्लकार प्रथमपुरुषः बहुवचनं दुर्योधनादयः इकारान्तः पुल्लिङ्गः दुर्योधनादिशब्दः प्रथमा विभक्तिः बहुवचनं कौरवाः अकारान्तः पुल्लिङ्गः कौरवशब्दः प्रथमा विभक्तिः बहुवचनं। सोच्याग्रमात्रां विशेषणं भूमिं विशेष्यः। दुर्योधनादयः विशेषणं कौरवाः विशेष्यः। सूचेः अग्रं सूच्यग्रं सूच्यग्रं मात्रा यस्याः सा सूच्याग्रमात्रा तां सूच्याग्रमात्रां। दुर्योधन आदि येषां ते दुर्योधनादयः। पर दुर्योधनादि कौरव सुई के नोक के बराबर भी भूमि देने को नहीं चाहे। ततः कृष्णसहायाः पाण्डवाः कौरवैः सह अयुध्यन्त कुरुक्षेत्रे। ततः अव्ययः कृष्णसहायाः अकारान्तः पुल्लिङ्गः कृष्णसहायशब्दः प्रथमा विभक्तिः बहुवचनं पाण्डवाः अकारान्तः पुल्लिङ्गः पाण्डवशब्दः प्रथमा विभक्तिः बहुवचनं कौरवैः अकारान्तः पुल्लिङ्गः कौरवशब्दः तृतीया विभक्तिः बहुवचनं सः अव्ययः अयुध्यन्त। युधसम्प्रहारे धातुः लङ्लकार प्रथमपुरुषः बहुवचनं कुरुक्षेत्रे अकारान्तः नपुंसकलिङ्गः कुरुक्षेत्रशब्दः सप्तमी विभक्तिः एकवचनम्। कृष्णसहायाः विशेषणं पाण्डवाः विशेष्यः। कृष्णस्य सहायः यस्य सः कृष्णसहायः ते कृष्णसहायाः। उसके बाद कृष्ण की सहायता वाले पांडव कुरुक्षेत्र में कौरवों के साथ युद्ध किए। दारुणतमः सह संग्रामो 18 दिनान्यभवत्। दारुणतमः अकारान्तः पुल्लिङ्गः दारुणतम शब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनाम पुल्लिङ्गः तत् शब्दः प्रथमा विभक्तिः एकवचनं संग्रामः अकारान्तः पुल्लिङ्गः संग्रामशब्दः प्रथमा विभक्तिः एकवचनं 18 नकारान्तः नपुंसकलिङ्गः 18 शब्दः द्वितीया विभक्तिः बहुवचनं दिनानि अकारान्तः नपुंसकलिङ्गः दिनशब्दः द्वितीया विभक्तिः बहुवचनम् अभवत्। भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। दारुणतमः सः विशेषणे संग्रामः विशेष्यः। इमे दारुणाः
अयमेषाम् अतिशयेन दारुणः दारुणतमः। भीषणतम वह युद्ध 18 दिन तक हुआ। भीष्मादीनां वीराणां दुर्योधनादीनां च राजपुत्राणां सहस्रशः आहुतयस्तस्मिन् रणयज्ञे पतिताः। भीष्मादीनाम् इकारान्तः पुल्लिङ्गः भीष्मादिशब्दः षष्ठी विभक्तिः बहुवचनं वीराणाम् अकारान्तः पुल्लिङ्गः वीरशब्दः षष्ठी विभक्तिः बहुवचनं दुर्योधनादीनाम् इकारान्तः पुल्लिङ्गः दुर्योधनादिशब्दः षष्ठी विभक्तिः बहुवचनं च अव्ययः राजपुत्राणाम् अकारान्तः पुल्लिङ्गः राजपुत्रशब्दः षष्ठी विभक्तिः बहुवचनं सहस्रशः अव्ययः आहुतयः इकारान्तः स्त्रीलिङ्गः आहुतिशब्दः प्रथमा विभक्तिः बहुवचनं तस्मिन् सर्वनामपुल्लिङ्ग तत्शब्दः सप्तमी विभक्तिः एकवचनं रणयज्ञे अकारान्तः पुल्लिङ्गः रणयज्ञशब्दः सप्तमी विभक्तिः एकवचनं पतिताः अकारान्तः पुल्लिङ्गः आकारान्तः स्त्रीलिङ्गः पतिता शब्दः प्रथमा विभक्तिः बहुवचनं। भीष्मादीनां विशेषणं वीराणां विशेष्यः दुर्योधनादीनां विशेषणं राजपुत्राणां विशेष्यः। पतिताः विशेषणम् आहुतयः विशेष्यः तस्मिन् विशेषणं रणयज्ञे विशेष्यः। भीष्म आदिर्येषां ते भीष्मादयः तेषां भीष्मादीनां दुर्योधन आदिर्येषां ते दुर्योधनादयः तेषां दुर्योधनादीनां राज्यः पुत्रः राजपुत्रः तेषां राजपुत्राणां रणश्चासो यज्ञश्च रणयज्ञः तस्मिन् रणयज्ञे भीष्मादि वीरों का और दुर्योधनादि राजपुत्रों का हजारों आहुतियाँ उस रणयज्ञ में गिरीं। भगवतः कृष्णस्य बुद्धिचातुर्येण भीमार्जुनयोर बाहुबलेन च पाण्डवाः विजयिनो अभवन्। भगवतः तकारान्तः पुल्लिङ्गः भगवत् शब्दः षष्ठी विभक्तिः एकवचनं कृष्णस्य अकारान्तः पुल्लिङ्गः कृष्णशब्दः षष्ठी विभक्तिः एकवचनं बुद्धिचातुर्येण अकारान्तः नपुंसकलिङ्ग बुद्धिचातुर्यशब्दः तृतीया विभक्तिः एकवचनं भीमार्जुनयोः अकारान्तः पुल्लिङ्गः भीमार्जुनशब्दः षष्ठी विभक्तिः द्विवचनं बाहुबलेन अकारान्तः पुल्लिङ्गः बाहुबलशब्दः तृतीया विभक्तिः एकवचनं च अव्ययः पाण्डवाः अकारान्तः पुल्लिङ्गः पाण्डवशब्दः प्रथमा विभक्तिः बहुवचनं विजयिनः अकारान्तः पुल्लिङ्गः विजयी नकारान्तः पुल्लिङ्गः विजयिन् शब्दः प्रथमा विभक्तिः बहुवचनम् अभवन् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। भगवतः विशेषणं कृष्णस्य विशेष्यः। विजयिनः विशेषणं पाण्डवाः विशेष्यः। बुद्धेः चातुर्यं बुद्धिचातुर्यं तेन बुद्धिचातुर्येण भीमश्च अर्जुनश्च भीमार्जुनौ तयोः भीमार्जुनयोः बाह्वो बलं बाहुबलं तेन बाहुबलेन। भगवान कृष्ण के बुद्धि चातुर्य से और भीम अर्जुन के बाहुबल से पांडव विजयी हुए। सुदीर्घं कालं च हस्तिनापुरे राज्यमशासुः। सुदीर्घम् अकारान्तः पुल्लिङ्गः सुदीर्घशब्दः द्वितीया विभक्तिः एकवचनं कालम् अकारान्तः पुल्लिङ्गः कालशब्दः द्वितीया विभक्तिः एकवचनं च अव्ययः हस्तिनापुरे अकारान्तः नपुंसकलिङ्गः हस्तिनापुरशब्दः सप्तमी विभक्तिः एकवचनं राज्यम् अकारान्तः नपुंसकलिङ्गः राज्यशब्दः द्वितीया विभक्तिः एकवचनम् अशासुः शासु अनुशिष्टौ धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। सुदीर्घं विशेषणं कालं विशेष्यः। सुष्ठु दीर्घं सुदीर्घः तं सुदीर्घम्। लंबे समय तक हस्तिनापुर में राज्य किए। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। यत्र अव्ययः
योगेश्वरः अकारान्तः पुल्लिङ्गः योगेश्वरशब्दः प्रथमा विभक्तिः एकवचनं। कृष्णः अकारान्तः पुल्लिङ्गः कृष्णशब्दः प्रथमा विभक्तिः एकवचनं। यत्र अव्ययः पार्थः अकारान्तः पुल्लिङ्गः पार्थशब्दः प्रथमा विभक्तिः एकवचनं। धनुर्धरः अकारान्तः पुल्लिङ्गः धनुर्धरशब्दः प्रथमा विभक्तिः एकवचनं। तत्र अव्ययः श्रीः ईकारान्तः स्त्रीलिङ्गः श्रीशब्दः प्रथमा विभक्तिः एकवचनं। विजयः अकारान्तः पुल्लिङ्गः विजयशब्दः प्रथमा विभक्तिः एकवचनं। भूतिः इकारान्तः स्त्रीलिङ्गः भूतिशब्दः प्रथमा विभक्तिः एकवचनं। ध्रुवा आकारान्तः स्त्रीलिङ्गः ध्रुवाशब्दः प्रथमा विभक्तिः एकवचनं। नीतिः इकारान्तः स्त्रीलिङ्गः नीतिशब्दः प्रथमा विभक्तिः एकवचनं। मतिः इकारान्तः स्त्रीलिङ्गः मतिशब्दः प्रथमा विभक्तिः एकवचनं। मम सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं। योगेश्वरः विशेषणं कृष्णः विशेष्यः। पार्थः विशेषणं धनुर्धरः विशेष्यः। ध्रुवा विशेषणं नीतिः विशेष्यः। योगानाम् ईश्वरः योगेश्वरः। पृथायाः अपत्यं पार्थः। धनुः धरतीति धनुः धारयति इति धनुर्धरः। जहाँ योगेश्वर कृष्ण, जहाँ धनुर्धारी अर्जुन, वहीं श्री विजय विभूति और अचल नीति है, ऐसा मेरा मत है। इति 37 पाठः।